ॐ श्री गणेशाय नमः। बुध पंचविंशतिनाम स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गोकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेषु दयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतिनाम स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गोकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेषु दयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतिनाम स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गोकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेषु दयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः
ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो
बुद्धिदाता धनप्रदः प्रियं गोकुलिकाश्यामं कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गोकुलिकाश्यामं कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गोकुलिकाश्यामं कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः
पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियंगुकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियंगुकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तदिनेवा पठेद्यस्तु लभते स मनोगताम्। ॐ श्री गणेशाय नमः। बुध पंचविंशतीनां स्तोत्रम्। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियंगुकुलिका श्यामम् कंजनेत्रो मनोहरः ग्रहोपमो रोहिण्यः
नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यामप्सुप्रदः लोकप्रियः सौम्यमूर्ति गुणदो गुणिवत्सलः पंचविंशति नामानि बुधस्येतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तदिनेवा पठेद्यस्तु लभते स मनोगताम्।